नमस्कार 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 जन्माद्यस्ययतोन्मयादितरतश्चार्थेष्वविज्ञस्वरार्ते ने ब्रह्महृदाय आदिकवये मुह्यन्तियं सूरयः तेजो वारिमुदां यथा विनिमयो यत्र त्रिसर्गो मृषा धामना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। अत्र एकादशः श्लोकः समाप्तः आसीत्, द्वादशः श्लोकः द्रष्टव्यः। अत्र नारदस्य वेदव्यासस्य च संवादः चलति। नारदस्य वचनम् अत्र द्वादशे श्लोके पुनः उत्तरत्र गच्छति। नैष्कर्म्यमप्यच्युत भाववर्जितं न शोभते ज्ञानमलं निरञ्जनम् कुतः पुनश्शश्वदभ्रमीश्वरे न चार्पितं कर्म यदप्यकारणम्। नैष्कर्म्यमपि अच्युतभाववर्जितं न शोभते ज्ञानम् अलं निरञ्जनम् कुतः पुनश्शश्वदभ्रम् ईश्वरे न चार्पितं कर्म यदपि अकारणम्। भगवद्भक्तेः माहात्म्यम् अस्मिन् श्लोके प्रतिपाद्यते। अच्युतभावः नाम भगवद्भक्तिः, भगवतः नाम अच्युतः इति। न विद्यते च्युतिः यस्य, सः अच्युतः। यत्र च्युतिः नास्ति, यः च्युतः न भवति, सः अच्युतः, अनन्तः इति यावत्। अच्युते भा अच्युत भावः, भगवति भक्तिः इत्यर्थः। भावो भक्तिः समुद्दिष्टः, भावुको भक्त उच्यते इत्यादि कोशमनुसृत्य भावशब्दस्य भक्तिः अर्थः। निष्कर्म्यमपि अच्युत भाववर्जितं न शोभते। सामान्यतः साधकस्य चेतनस्य, यः मोक्षसाधनाय प्रवर्तते, तादृशस्य साधकस्य चेतनस्य सर्वश्रेष्ठं साधनं नाम नैष्कर्म्यम्। नैष्कर्म्यं नाम संन्यासः इत्यर्थः। अनेके अर्थाः सन्ति नैष्कर्म्यम् इति शब्दस्य। संन्यासः किमर्थं नैष्कर्म्यम् इत्युच्यते? संन्यासिनां यथा गृहस्थानां ब्रह्मचारिणां च कर्मविशेषः भवति, तादृशकर्मविशेषः तेषां नास्ति। गृहस्थानां तावत् पाकः कर्तव्यः प्रतिदिनं भोजनाय। पाकः जातश्चेत् तस्य पाकस्य वैश्वदेवः इति एक आहुतिदानं कर्तव्यम्। तदनन्तरम् अन्येषां ये तु आश्रितवर्गः भवति, ये तु आश्रिताः भवन्ति, तेषां भोजनं कारयित्वा तदनन्तरं स्वयं भोजनं स्वीकर्तव्यम्। सन्यासिनां तु अयं क्लेशः नास्ति, सः स्वयं पाकादिकं न करोति। गृहस्थाः यत् पाकादिकं कुर्वन्ति, तेषां गृहं भिक्षा स्वीकाराय गच्छन्ति, ते तु भगवन्निवेदितं नैवेद्यम् एतेषां ददति, अतः एतेषां भिक्षवः इति नाम। भिक्षाद्वारा ते उदरपोषणं कुर्वन्ति, न कदापि स्वस्य उदरपोषणाय स्वयमेव धनादिकम् अर्जयन्ति। तथा च
तेषां तादृश कर्म किमपि न भवति, धनार्जनार्थं कर्म न भवति, शरीरस्य पोषणार्थं कर्म न भवति, अतः एते निष्कर्मिणः इत्युच्यन्ते। तत् अतः एतेषां भावः, ये सन्यासिनां निष्कर्मणः भावः नैष्कर्म्यं, नाम कर्मरहितता सन्यासम् इत्युच्यते। सामान्यतः मोक्षाय सन्यासाश्रमः अत्यन्तम् अपेक्षितः। ये सन्यासिनो भवन्ति ते ब्रह्मनिष्ठाः भवन्ति, तेषां संसारः न भवति, पत्नीपुत्रादि गेहदेहादि सम्बन्धः नास्ति। एतन्निमित्तं ते आत्मनः श्रेयसि प्रवर्तन्ते, आत्मनः श्रेयः एव तेषां परममुख्यं ध्येयं भवति, एतदर्थं ते मोक्षमाप्नुवन्ति इति सन्यासिनः मुक्ताः भवन्ति, ते तु सन्यासिनः जीवन्मुक्तसदृशाः इत्यादि वाक्यं शास्त्रेषु श्रूयते। परन्तु ये सन्यासिनः तेषु अच्युतभावः नास्ति चेत् तेषां सन्यासः अपि न शोभते। न शोभते नाम किं? तेन मोक्षः न प्राप्यते इत्यर्थः। तथा च सन्यासेन, सन्यासमार्गेण मोक्षः प्राप्तव्यश्चेत् सर्वत्यागः न कर्तव्यः, भगवद्भक्तेः अपि त्यागः न कर्तव्यः। भगवद्भक्तिः तस्य अत्यन्तं मुख्यं, विना भगवद्भक्ति नैष्कर्म्यम् अपि न शोभते इति एतस्य वाक्यस्य अर्थः। नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते, नैष्कर्म्यमपि सन्यासः अपि अच्युतभाववर्जितं सत् अच्युत भगवति भक्तिः नास्ति चेत् न शोभते, न स्वकार्यसमर्थो भवति, नाम मोक्षं मोक्षस्य दाने समर्थो न भवति। ज्ञानमलं निरञ्जनम्, एवं निरञ्जनम् अलं ज्ञानमपि अच्युतभाववर्जितं न शोभते। इदानीं सः अपरोक्षज्ञानं प्राप्तवान् इति स्वीकुर्मः, सः जातापरोक्षी अस्ति, अथवा शास्त्रादिकं सम्यगधीत्य वेदचतुष्टयं तथा महाभारतादिकं सर्वमप्यधीत्य विशिष्य ज्ञानीयति अस्ति, परन्तु तस्मिन् भगवद्भक्तिः नास्ति चेत् तादृशं ज्ञानमपि न शोभते। क्वचित् ज्ञानं न शोभते, कदा? तज्ज्ञानं साञ्जनं स्यात् चेत्, अञ्जनं नाम दोषः, दोषयुतं ज्ञानं नाम अयथार्थज्ञानपूर्णं ज्ञानं, तत्र अनेके अयथार्थविषयाः यदा अन्तर्गताः तादृशं ज्ञानं यद्वर्तते, संशयात्मकं वा अथवा अयथाभूतं वा विपर्ययभूतं वा ज्ञानं स्यात्, तत् ज्ञानं न शोभते। न शोभते इत्यस्य कोऽर्थः मोक्षदानाय समर्थं न भवति इत्यर्थः। यद्यपि मोक्षदानाय ज्ञानं समर्थम् इति केचन वदन्ति, भक्तिः समर्था इति अन्ये वदन्ति। ज्ञानं किं केन भवति? ज्ञानं नैज मुक्तिर्नैज सुखानुभूतिरमला भक्तिश्च तत्साधनम् इत्यनेके वदन्ति। मोक्षो नाम कः? मुक्तिः नैज सुखानुभूतिः, स्वभावसहज आनन्दस्य, स्वात्मस्वरूपभूतस्य आनन्दस्य अनुभवः एव मुक्तिः। मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः इति, अन्यथा रूपं सर्वं परित्यज्य स्वरूपस्यैव अनुभवस्थितिः या वर्तते सा मुक्तिः इत्युच्यते। तादृशमुक्तेः परममुख्यं साधनं किम् इति चेत् भक्तिश्च तत्साधनं। कीदृशी भक्तिः? अमला भक्तिश्च तत्साधनम्, अमला भक्तिरेव मोक्षस्य साधनम् इत्यनेके दार्शनिकाः निगदन्ति। केचन दार्शनिकाः ज्ञानमेव मोक्षसाधनं, ज्ञानेनैव परं पदं, परं पदं ज्ञानेनैव भवति, तमेवं विद्वान् अमृत इह भवति, नान्यः पन्था अयनाय विद्यते इति पुरुषसूक्तस्य मन्त्रे विद्वान् अमृतः भवति। विद्वान् नाम ज्ञानी इत्यर्थः। तथा च ज्ञात्वैव मुक्तिमभ्येति इत्यादिषु सर्वत्रापि ज्ञानेन मुक्तिः इत्यस्ति। अतः ज्ञानमेव मोक्षसाधनम् इति केचन वदन्ति, भक्तिरेव मोक्षसाधनम् इति केचन वदन्ति। परन्तु यत्र ज्ञानेन मुक्तिः तत्र भक्तिसहकृतेन ज्ञानेनैव मुक्तिः। विना भक्ति यज्ज्ञानं तज्ज्ञानं मोक्षसाधनं न भवति। यतः ज्ञानं नाम किं? ज्ञानं नाम परमात्मा सर्वोत्तमः, तादृशः शास्त्रेषु भगवतः विषये एवमुक्तम् एवमुक्तम् इत्यादि शास्त्रोक्तज्ञानं खलु। तज्ज्ञानं भगवति भक्तिरहितं चेत्, तादृशं ज्ञानं शुष्कपाण्डित्यम् इत्युच्यते। तेन पाण्डित्येन मोक्षभगवतः अनुग्रहः नैव लभ्यते।
अतएव उच्यते व्याधस्याचरणं ध्रुवस्य च वयो विद्या गजेन्द्रस्य वा का जातिर्विदुरस्य यादवपतेः उग्रस्य किं पौरुषं कुब्जायाः कमनीयरूपमधिकं किं तत्सुदाम्नो धनं भक्त्या तुष्यति केवलं न तु गुणैः भक्तिप्रियः केशवः इति अस्य अभिप्राय कः व्याधस्य आचरणं धर्मव्याधः इत्यस्ति तस्य भगवान् प्रीतः जातः तस्य यद्यपि आचरणं मांसव्यापारादिरूपम् आचरणम् आचरणस्य प्राधान्यं न भक्तिपुरस्सरं भगवदुद्दिष्टमिदमिति ते कर्म कुर्वन्ति तेन भगवान् प्रीतः भवति ध्रुवस्य च वयः केवलं पञ्चमे वर्षे एव भगवान् तस्य अनुग्रहं प्रादात् तत् अतः एतादृशं वयः अस्ति देवः माम् अनुकुर्यादेव अनुग्रहं कुर्यादेव इत्याक्षेपं न शक्यते वयः मुख्यं नास्ति भक्तिरेव प्रधानम् ध्रुवस्य च वयो विद्या गजेन्द्रस्य वा गजेन्द्रस्य का विद्या आसीत् कस्मिन् गुरुकुले अधीतवान् गजेन्द्रः अतापि भक्त्या केवलं खलु भगवान् गजेन्द्रम् उद्धार एवं का जातिर्विदुरस्य विदुरस्य जातिः का शूद्रजातिः अतापि सोऽपि मोक्षं प्राप भगवान् श्रीकृष्णः तस्य गृहं गत्वा क्षीरपानं चकार अन्यस्य भीष्मस्य वा द्रोणस्य वा दुर्योधनस्य वा गृहं न जगाम यदा कृष्णसन्धानकाले अतः का जातिर्विदुरस्य यादवपतेः उग्रस्य किं पौरुषम् उग्रसेनः अस्ति तस्मिन् पौरुषमस्ति वा तस्य पुत्रे एव विशिष्य पौरुषम् आसीत् कंसे अतापि उग्रसेनम् अनुजग्राह खलु भगवान् कृष्णः तथा च पौरुषम् अनुसृत्य न भगवान् प्रीणाति भक्तिरेव मुख्यं कारणं भवति कुब्जायाः कमनीयरूपमधिकं किमस्ति रूपेण भगवान् प्रीणाति कुब्जायाः त्रिवक्रा इति तस्याः नाम तामपि अनुजग्राह भगवान् कृष्णः तथा च रूपं तत्र मुख्यं कारणं न भवति भक्तिरेव कारणं भवति एवं किं तत् सुदाम्नो धनं धनं गृहीत्वा भगवान् न प्रीणाति सुदाम सः कुचेल इति व्यवह्रियमाणः आसीत् तमपि अनुजग्राह भगवान् श्रीकृष्णः तथा च तत्र किं कारणमस्ति भक्तिरेव कारणमस्ति अतः भक्त्या तुष्यति केवलं न तु गुणैः भक्तिप्रियः केशवः इत्थञ्च ज्ञानमस्ति चेदपि ज्ञानिनां कृते भगवान् अनुगृह्णाति तत्र ज्ञानं निमित्तं न भवति यदा अधिकं ज्ञानं भवति तदा भक्तिरप्यधिका भवति यतः का नाम भक्तिः माहात्म्यज्ञानपूर्विका प्रीतिरेव भक्तिः केवला प्रीतिः भक्तिः इति नोच्यते केवला प्रीतिः पुत्रे पितुः अथवा पुत्रे मातुः प्रीतिः भवति पुत्रे विद्यमाना प्रीतिः किं भक्तिः वात्सल्यम् इत्युच्यते एवं पतिपत्न्योः दम्पत्योः मध्ये प्रीतिः भवति सापि प्रीतिः भक्तिः इति नोच्यते कुतः प्रेम इत्युच्यते भक्तिः इति उच्यते यस्मिन् पितरि वा गुरौ वा देवे वा माहात्म्यज्ञानपूर्वकप्रीतिः यत्र भवति तत्रैव भक्तिशब्दाभिधेयता भवति तथा च भक्तिः नाम प्रीतिरेव परन्तु माहात्म्यज्ञानपूर्विका प्रीतिः भक्तिः इत्युच्यते भगवति यस्य पुरुषस्य माहात्म्यम् अधिकं ज्ञातमस्ति अधिकं माहात्म्यज्ञानम् अस्ति चेत् तस्य प्रीतिरपि अधिका भवितुमर्हति अतः ज्ञानिनाम् अनुग्रहः कुतः इति चेत् ज्ञानी प्रियतमोतो मे भगवान् एव वदति मम ज्ञानी ज्ञानी त्वात्मैव मे मतम् इत्यादि वदति गीतायां तथा च ज्ञानिनै ज्ञानिनी तावतीं प्रीतिं किमर्थं भगवान् प्रदर्शयति इति चेत् तत्र भक्तिः अधिकतया वर्तते इत्यत एव यदि भक्तिः नास्ति न शोभते ज्ञानमलं निरञ्जनं निरञ्जनम् अलं ज्ञानं चेदपि यदि तत्र भक्तिर्नास्ति तर्हि तादृशा प्रीतिः तादृशा निरञ्जनं ज्ञानं नैव शोभते कुतः पुनः शश्वत अदभ्रमीश्वरे न चार्पितं कर्म यदप्यकारणं यदा ज्ञानमेव भक्तिरहितं न शोभते तदा कर्म कथं वा शोभते भक्तिरहितं कर्म यज्ञयागादिरूपं कर्म अथवा भगवत्पूजारूपं कर्म तद्भक्तिरहितं कथं वा शोभते ज्ञानमेव भक्तिरहितं न शोभते किमुत किमुत्यन्यायः इत्युच्यते ज्ञानं तावत् कर्मणः सकाशात् उत्कृष्टम् तादृशं ज्ञानमेव भक्तिरहितं भगवत्प्रीतिजनकं यदा न भवति एवं तर्हि कर्म कथं वा शोभते कीदृशं कर्म न चार्पितं कर्म
सर्वं कर्म भगवती अर् अर्पितं भवेत् श्रीकृष्णार्पणमस्तु इति भगवती अर्पितं कर्म भवेत् यत् भगवत् ना भगवती नार्पितं कर्म न च अर्पितं कर्म यदपि अकारणं तच्च कर्म न मोक्षकारणं भवति अतः कुतः पुनः इति तु कैमुत्यन्याये यदा ज्ञानं भगवद्भाववर्जितं यथा यदा न शोभते तदा भगवती अनर्पितं कर्म भगवद्भाववर्जितं कुतो वा तत् शोभते अतः सर्वस्मिन् कर्मणि सर्वस्मिन् ज्ञानार्जने सर्वत्रापि नैष्कर्म्ये भगवद्भक्तिरपेक्षिता अनुस्यूततया एकं पुष्पस्य माला एका भवति तस्यां मालायाम् अनेकानि पुष्पाणि भवन्ति परन्तु अनुस्यूततया एकः तन्तुः भवति खलु यथा तन्तुः तत्र अनुस्यूतः तथा भक्तिः सर्वस्मिन् कर्मणि सर्वस्मिन् ज्ञानार्जने सर्वस्मिन् नैष्कर्म्यादिकर्मणि अवश्यम् अनुस्यूता भवेत् भक्तेः अनुस्यूतता यत्र नास्ति कर्म क्रियते परन्तु अच्युतभाववर्जितं कर्म नैष्कर्म्यं नाम संन्यासः स्वीकृतः परन्तु तत्र अच्युतभावः नाम भगवद्भक्तिः नास्ति एवं भगवतः विशिष्य ज्ञानं शास्त्राध्ययन प्रापितं वर्तते तादृशं ज्ञानं भक्तिवर्जितं वर्तते एतादृशं ज्ञानं वा एतादृशं नैष्कर्म्यं वा एतादृशं यज्ञादिकर्म वा न मोक्षसाधनाय शोभते मोक्षसाधनं तावत् भक्तिसहितेन कर्मण भक्तिसहितेन ज्ञानेन भक्तिसहितेन नैष्कर्म्येण च भवितुम् अर्हति एतेन किं निश्चितं भक्तिरेव मुख्या भगवान् भक्त्यैव तुष्टिमभ्येति विष्णुर्नान्येन केनचित् विष्णुः भक्त्या एव तुष्टिमभ्येति अन्येन केनचित् न तुष्टिमभ्येति ज्ञानेन प्रीतः भवति ज्ञानी ज्ञानी त्वात्मैव इत्यादि वाक्यमस्ति खलु इति चेत् ज्ञानं भगवद्भक्त्या युतञ्चेदेव भगवत्प्रीतिजनकं भवति नान्यथा इति तु अस्य द्वादशस्य श्लोकस्य अभिप्रायः अद्य एतावता एव स्थगयामः श्वः एकादशी भविष्यति तत्र मम मीटिङ्ग् इत्यादि अस्ति तत्काले अतः श्वः पाठः न भविता इदानीं न श्रूयते एवं न श्रूयते वा इदानीं श्रूयते किम् श्रूयते खलु तत्र श्वः एकादशी भविष्यति एकादश्यां मम किञ्चित् मीटिङ्ग् इत्यादि अस्ति अतः कालावकाशः न भवति द्वादश्यामपि अस्माकं विद्यार्थिनां सभा वर्तते आन्लैन् सभा तत्र भागः वोढव्यः अस्ति द्वादश्यामपि अतः श्वः परश्वः दिवसद्वयं पाठः न भवति शुक्रवासरे शुक्रवासरे भविष्यति तथा धन्यवादः शुक्रवासरे धन्यवादः Всё, спасибо. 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 Спасибо.